अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः। वाक्यपदीयम् अत्र इदानीम् अस्माकं विषयः अस्ति कः श्लोक 119 पर्यन्तम् अस्माकम् अभवत्। इदानीं 20+100 इति श्लोकः अस्माभिः करणीयः। अस्तु, शब्दात् जगत् इति जगतः कारणं शब्दः इति अस्ति। तद्दिनेव उक्तवान्। इतः पूर्वं यदा एकत्र वयं चर्चां कृतवन्तः तत्र एतस्य प्रपञ्चस्य कारणं शब्दः अस्ति इति विषये चर्चा चलति। 118 तः आरभ्य 124 पर्यन्तं सर्वत्र वाग्रूपत्वम् इति विषयः चलति। तर्हि तत्र यदा वयम् अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः इत्यत्र यदा वयं चर्चां कृतवन्तः तत्र अहं तदा उक्तवान् इति भवन्तः कदाचित् स्मर्युः। भगवता भर्तृहरिणा परिणामः इति विवर्तः इति समानार्थे प्रयुक्तः। यदि विवर्तते इति तत्र अस्ति अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः इति तत्र विवरणमस्ति। तत्र विवर्तते इति अत्र वयं पश्यामः शब्दस्य परिणामोऽयम् इत्याम्नाय विदो विदुः इति अग्रिमकारिका। तत्र परिणामशब्दस्य प्रयोगः कृतः। तेन कारणेन आचार्यः विवर्तपक्षे अस्ति वा परिणामपक्षे अस्ति वा इति किञ्चित् समस्या। अथवा एवं वयम् ऊहं कुर्मः, तर्कं कुर्मः, पर्यायार्थे अर्थात् विवर्तार्थे एव परिणामस्यापि प्रयोगः आचार्येण कृतः इति अस्माभिः स्वीकर्तव्यं भवति। समानार्थे, कारण विवर्तः इति भिन्नः, परिणामः इति भिन्नः। एतयोः द्वयोः मध्ये यदि पश्यामः चेत् मूलतः अर्थभेदः अस्ति। यदा रज्जोः सर्पारोपः इति विषयः तत्र विवर्तः भवति। दधि दुग्धस्य दधिरूपेण परिणामः इति परिणामः भवति। यत् प्रत्यागन्तुं न शक्नोति, रूपपरिवर्तनं न भवति। यदा दुग्धं, अहं सर्वदा वदामि, दधि तु दुग्धरूपेण पुनः परिवर्तनं न भवति, परन्तु प्रकाशस्य कारणेन प्रकाशेन सर्पः तु रज्जुरूपेण पुनः अपि परिवर्तते इति भेदः विवर्त परिणामयोः अस्ति। परन्तु वाक्यपदीयकारेण वस्तुतः कथं तस्य प्रयोगः कृतः इति विषये किञ्चिदस्ति समस्या। परन्तु वयम् एवमेव स्वीकुर्मः, वाक्यपदीयकारस्य एतत् सः विवर्तार्थे परिणामस्यापि प्रयोगं कृतवान् इति वयं चिन्तयामः। तस्य आधारेण एवम् एतां कारिकां वयं पश्यामः। कारिकां पठामि।
तदनन्तरम् अग्रे चर्चां कुर्मः। शब्दादेव सृष्टिरित्याह। शब्दादेव सृष्टिः अर्थात् एतस्य दृश्यप्रपञ्चस्य सृष्टिः शब्दात् भवति, शब्दादेव अस्ति इति उत्पत्ति। सृष्टि नाम उत्पत्ति। यद् वयं पश्यामः, यः दृश्यप्रपञ्चः दृश्यते पुरतः, तस्य सृष्टिरेव शब्दात् भवति इति अत्र चर्चायाः विषयः अस्य कारिका। पठामः कारिकां, तदनन्तरम् अग्रे पश्यामः। शब्दस्य परिणामोऽयं शब्दस्य परिणामोऽयं यत् इत्याम्नाय विदो विदुः यत् इत्याम्नाय विदो इति तत्र इत्याम्नाय शब्दस्य परिमाणोऽयं इत्याम्नाय विदो विदुः छन्दोभ्य एव प्रथमम् एतद्विश्वं व्यवर्तत। पुनरेकवारं। शब्दस्य परिणामोऽयं इत्याम्नाय विदो विदुः छन्दोभ्य एव प्रथमम् एतद्विश्वं व्यवर्तत। एवं तर्हि अत्र पश्यामः, शब्दस्य परिणामः अयम् इति आम्नायविदः विदुः। विदुः इति कथयन्ति, अवगच्छन्ति इत्यर्थः। छन्दोभ्यः एव प्रथमम् एतद्विश्वं व्यवर्तत इति अस्ति। शब्दस्य परिणामः अयम् इति आम्नायविदुः विदः आम्नायविदः विदुः। आम्नायविदः इत्युक्ते वेदतत्त्वज्ञाः इत्यर्थः। छन्दोभ्यः एव प्रथमम् एतद्विश्वं व्यवर्तत। तत्र अयं शब्दस्य परिणामः इति। अयम् इत्युक्ते पुरतः दृश्यमानः संसारः। अयम् इत्युक्ते संसारः। अयम् इति संसारः दृश्यप्रपञ्चम्। कस्य परिणामः इति? शब्दस्य परिणामः। शब्दस्य परिणामः इत्युच्यते। इति शब्दस्यैव, अर्थात् शब्दः परिणतः इति आम्नायविदः विदुः। आम्नायविदः वेदविदः विदुः कथयन्ति, अवगच्छन्ति इत्यर्थः। विदुः एतद्विश्वं प्रथमं छन्दोभ्यः व्यवर्तत। अर्थात् एतद्विश्वं प्रथमं सृष्टि आदौ कुतः? छन्दोभ्यः। छन्दोभ्यः इत्युक्ते वेदेभ्यः इत्यर्थः। वेदेभ्यः एव, वेदस्य विवर्तः अस्ति एषः इति। वेदस्य विवर्तः अस्ति इत्युक्ते ओङ्कारस्य अथवा शब्दस्य इत्यर्थः स्वीकरणीयः अत्र। तर्हि तत्र वस्तुतः कारिकायाः अर्थः अत्यन्तः सरलः, किमपि नास्ति, स्पष्टमस्ति। अयं शब्दस्य परिणामः इति आम्नायविदः विदुः। अर्थात् एषः प्रपञ्चः
अथवा अयं संसारः शब्दस्य परिणामः, शब्दस्य परिणामः जातः, एतत् परिणतः, शब्द एव परिणतः इति आम्नाय विदुः वेदतत्त्वज्ञाः अवगच्छन्ति। एतद्विश्वं प्रथमं छन्दोभ्यः व्यवर्तत, छन्दोभ्यः व्यवर्तत। एतस्य विश्वस्य सृष्टि प्रथमतया ओंकारात्, प्रणवात्, शब्दात् व्यवर्तत अभवत्, तस्य व्यावृत्तिः अभवत्, व्यावृत्तिः अभवत्। वेदस्य विवर्तः अस्ति, विवर्तः अस्ति अयं संसारः इति वस्तुतः एतस्य आशयः। इत्युक्ते किञ्चित् चर्चां कुर्मः। शब्दः एव एतस्य प्रपञ्चस्य उपादानकारणम् इति अस्ति तस्य आशयः। उपादानकारणम् इति उच्यते। अर्थात् एतस्य प्रपञ्चस्य, एतस्य विश्वस्य सृष्टौ उपादानकारणं शब्दः। कार्यनियतपूर्ववृत्तिः भवति उपादानकारणम्। इत्युक्ते तस्य सृष्टौ, कस्यापि सृष्टौ, निर्माणे निर्मितौ अत्यन्तम् अनिवार्यं यः वस्तुविशेषः भवति, सः वस्तुविशेषः भवति उपादानकारणम् इत्युच्यते। कार्यनियतपूर्ववृत्तिः अस्ति कारणं। तत्र अत्यन्तम् अपेक्षितम्, अत्यन्तम् अनिवार्यं यदस्ति तद् उपादानकारणम्। यदा उदाहरणाय नैयायिकानाम् उपादानकारणं, प्रपञ्चसृष्टौ उपादानकारणमस्ति परमाणुः। सांख्यसिद्धान्ते, सांख्यदर्शने, सांख्यसिद्धान्तानुसारं सुखदुःखमोहसमन्वितः प्रधानम् इत्युच्यते, प्रधानम् इत्युच्यते। तत् कारणं भवति, प्रधानं कारणं भवति। वेदान्तिनां कृते मायासमन्वितं ब्रह्म कारणं भवति। ब्रह्मणः तत्र माया, तदेव प्रपञ्चस्य, दृश्यप्रपञ्चस्य कारणं माया अस्ति। ब्रह्मणः विवर्तः माया अस्ति। तत्र नैयायिकानां जगत्कारणं परमाणुः अस्ति। तत्र किञ्चित् युक्तिः दृश्यते। कारणं जगत् अस्ति, तत्र परमाणु अस्ति, तर्हि परमाणोः परिणामः, परिणतः भवति, तत्र कारणं भवितुम् अर्हति जगत्। परन्तु शब्दः प्रपञ्चरूपेण कथं परिणतः, तत्र का युक्तिः अस्ति इति विषयः। शब्दस्य किं प्रपञ्चस्य उपादानकारणं भवति इति विषयः। कारण श्रवणेन्द्रियस्य विषयः अस्ति शब्दः, शब्दस्य धर्मः। यदा वयं गौः इति वदामि, तत्र यदा गौः इति प्राणिविशेषे वर्तमानः कः अंशः, श्रवणेन्द्रियस्य विषयः भवति। कारण तत्र प्रपञ्चे, दृश्यप्रपञ्चे गौः अस्ति, गौः अस्ति। तर्हि तत्र शब्दस्य धर्मः कः अस्ति, श्रवणेन्द्रियगोचरत्वम्। तर्हि शब्दः कारणं भवति कस्य, गौः इति। कारण दृश्यप्रपञ्चस्य, संसारस्य कारणं शब्दः इति। तर्हि प्रश्नः, गौः इति पदार्थे कः अंशः श्रवणस्य विषयः भवति, श्रवणेन्द्रियस्य विषयः भवति इति प्रश्नः। कारण तत्र शब्दः भवति चेत् तद् वक्तव्यं भवति, उपादानकारणं किमस्ति। कारण शब्दः तु श्रोत्रेन्द्रियग्राह्यः भवति। तर्हि गोवस्तुनि, गोपदार्थे कः अंशः श्रवणेन्द्रियस्य भागः भवति।
पदार्थे, शब्दे पदार्थे। तर्हि एतस्य विषयस्य उत्तरम् अस्माभिः चिन्तनीयं भवति। केवलं शब्दस्य परिणामः, केवलं शब्दस्य परिणामः अयं संसारः इत्युच्यते चेत् तत् पर्याप्तमात्रं न भवति। तत्र इतोपि किञ्चित् विवरणम् अपेक्षितमेव भवति। तत्र चत्वारः शब्दभेदाः सन्ति। परा, पश्यन्ति, मध्यमा, वैखरी इति। चत्वारः शब्दभेदाः। चतुर्षु शब्दभेदेषु तत्र कर्म यदा वयं चर्चां कुर्मः चेत् कति शब्दाः, कति प्रकाराः? चत्वारः। परा, पश्यन्ति, मध्यमा, वैखरी इति चत्वारः भेदाः। तत्र कस्मिन् शब्दभेदे जगतः उपादानकारणत्वम् अस्ति इति अन्वेष्टव्यम् अस्माभिः। तर्हि वैखरी इत्यत्र तु नास्ति एव। तत्र किञ्चित् वक्तव्यं भवति। तत्र शक्तिद्वयमस्ति शब्दस्य, तद्वयं पूर्वं चर्चितवन्तः। शब्दस्य शक्तिद्वयम्, एकं तु श्रुतिशक्ति, अपरं तु अर्थशक्ति। इत्युक्ते वाच्यवाचकत्वम् अस्ति तत्र। तत्र श्रुतिशक्ति, अर्थशक्ति इति वस्तुतः शब्दस्य वाच्यवाचकानि भवन्ति। अर्थः वाच्यं भवति, श्रुतिवाचकं भवति। एतौ एव श्रुतिशक्ति अनन्तरम् अर्थशक्ति। तद् वस्तुतः शब्दतत्त्वस्य नामात्मकरूपेण अनन्तरं रूपात्मकभावेन च तस्य विवर्तः भवति। अर्थात् शब्दतत्त्वस्य विवर्तभावः अस्ति, नामात्मक अनन्तरं रूपात्मकत्वम् इति। एक एव शब्दः नामात्मकरूपेण अपि भवति, रूपात्मकरूपेण अपि भवति। नामात्मकभावेन अपि भवति, रूपात्मकभावेन अपि भवति। नाम इति शब्दः, ध्वनिः, रूपं नाम पदार्थः। तेन कारणेन नामात्मकत्वमपि तत्र भवति, श्रुतिशक्तिः भवति, अर्थशक्तिः भवति। तेन कारणेन गौ इत्युच्यते, तर्हि गौ इति शब्दः अपि गृह्यते, गौ इति अर्थः अपि तत्र गौ इति शब्दे वर्तते। वयं गौः इति वदामः, तर्हि गौ इति वयं वदामः चेत् गौः इति शब्दः अपि भवति, तत्र गौः इति अर्थः अपि भवति। अर्थद्वयमपि भवति। गौ इति शब्दः अपि अस्ति, गौ इति अर्थः अपि अस्ति, पदार्थः। तस्मादेव गोशब्दः नामात्मकमस्ति, गो इति अर्थः रूपात्मकता अस्ति। अर्थात् तत्र गोशब्दः नामात्मकमस्ति, गो इति अर्थः तु किं भवति? रूपात्मकमस्ति। नामात्मकत्वमपि तत्र वर्तते, रूपात्मकत्वमपि तत्र वर्तते इत्यर्थः। कुत्र? गौ इति शब्दे। तर्हि गौ इति शब्दे वर्तमान नाम्नः रूपस्य च कारणं शब्दतत्त्वमस्ति। कुत्र वर्तमानस्य? गौः इति शब्दे वर्तमानस्य, गौः इति शब्दे वर्तमानस्य नाम्नः तथा रूपस्य च कारणं किं भवति? शब्दतत्त्वं भवति। कारणम् उभयमपि तस्य अस्ति। कारण शब्दस्य किं किम् अस्ति? श्रुतिशक्तिः अस्ति, अर्थशक्ति इत्युक्तं। तेन कारणेन तत् नामात्मकं रूपात्मकं भवति इति वयम् अस्माभिः उक्तवन्तः। तर्हि पश्यतु, इदानीं वयं पश्यामः
रूप शब्द गौः इति शब्दे वर्तमानस्य नाम्नः रूपस्य च कारणं शब्दतत्त्वम् अस्ति। एवमस्ति। इदानीं परमाणुः कारणम् इति वयं वक्तुं न शक्नुमः। किमर्थम् इत्युक्ते परमाणु सर्वदा मूर्तस्य कारणं भवति। परमाणु तु मूर्तवस्तुनः कारणं भवति द्रव्यस्य। शब्दस्य नामरूपत्वं नाम अमूर्तमस्ति। परमाणु सर्वदा मूर्तस्य कारणं भवितुम् अर्हति, नाम्नः कारणं भवितुम् अर्हति। कारणं तत्र परमाणोः रोल् नास्ति, नाम्नः कारणं भवितुं नार्हति। तत्र घटे वर्तमानः पार्थिवांशः यद्भवति, तत्र पृथ्वी सम्बन्धी यः अंशः मृत्तिका, तत्तु परमाणुः भवितुम् अर्हति। यदा एकः घटः, तस्मिन् घटे वर्तमानः पार्थिवांशः, पार्थिवांशः नाम मृत्तिका यत्किमपि, तत् परमाणोः भवति, तस्य कारणं परमाणुः भवितुम् अर्हति। परन्तु किमस्ति, तत्र घटः इति नाम अस्ति खलु, घटः इति नाम कुतः आयाति? घटः इति नाम कुतः आयाति इति प्रश्नः। तत्र घटनामं तु शब्दादेव, अनन्तरं घटरूपं तु पृथ्वीतः, एवं वक्तुं न शक्यते। कारणं तत्र भिन्न भिन्न एतत् न भवितुमर्हति। तत्र कारणं तु घटनाम एकस्मात् भवति, घटरूपता पदार्थस्य अपरस्मात् भवति इति तु न भवति। हाँ, तर्हि क्षम्यताम्, तत्र एवमस्ति। हाँ, तर्हि परमाणु मूर्तद्रव्यस्य कारणं भवितुमर्हति, द्रव्यस्य कारणं भवितुमर्हति, एतस्य तु न भवितुमर्हति, नाम्नः कारणं भवितुं नार्हति परमाणु। कारणं तथा तत्र मूर्तत्वं नास्ति खलु। घटः इति शब्दः, तस्य मूर्तत्वं नास्ति, तेन कारणेन तद् भवितुं नार्हति। तर्हि घटस्य पार्थिवांशः पृथिवी इति परमाणुतः भवति, परन्तु घटः इति नाम तु कुतः भवति इति संशयः। तर्हि घट इति नाम शब्दात्, अनन्तरं घट इति रूपं पृथिवीतः इति वक्तुं शक्यते वा? तन्न शक्यते। किमर्थं न शक्यते? तत्र किमस्ति इत्युक्ते पदार्थेषु वर्तमान नाम इव रूपाणि अपि, रूपमपि, अर्थात् नाम इव, नाम शब्दात् उत्पद्यते, तद् रूपमपि शब्दादेव उत्पद्यते। अन्यथा शब्दश्रवणात् रूपस्य प्रतीतिः न भवति।
अरे एक शब्दः यस्य उपादानकारणम् एकम्, तद् अर्थस्य उपादानकारणम् अन्यत् इति भवति चेत् शब्दस्य श्रवणेन तत्र परस्परसम्बन्धः एव न भवति, परस्परसम्बन्धः एव न भवति। शब्दस्य उपादानकारणं गौ इति शब्दस्य उपादानकारणं गौ इति नाम्नः उपादानकारणं शब्दः, पार्थिवस्य घटः इति वस्तुनः उपादानकारणं परमाणु। तर्हि शब्द इति उच्चार्यते, अर्थस्य बोधः कथं भवति? तत्तु न भवति। शब्दश्रवणात् रूपस्य प्रतीति न भवति इति तत्र लोजिक्। रूपदर्शनेन तत्र किं भवति? एकं रूपं पश्यामः, रूपं पश्यामः चेत् तस्य प्रथमं कस्य प्रतीतिः भवति? तस्य गन्धस्य प्रतीतिः भवति वा शब्दस्य प्रतीतिः वा? प्रथमं तु शब्दस्य एव प्रतीतिः भवति, शब्दस्य एव प्रतीतिः भवति। तत्र तस्मादेव पदार्थानां नामरूपाणि इव अर्थरूपाणामपि शब्द एव तत्र कारणम् इति। तेन कारणेन श्रुतिशक्ति अर्थशक्ति एतद्वयं मिलित्वा यथाक्रमं शब्दं श्रावयति, अनन्तरम् अर्थं दर्शयति। तदेव श्रुतिशक्ति अर्थशक्ति एतयोः कार्यं किं करोति? यथाक्रमं शब्दं घटः यदा पटः वा गौः वा इति शब्दं श्रावयति, अनन्तरं तत् किं करोति? तस्य अर्थमपि दर्शयति। यदा श्रावयति तन्नाम, यद् दर्शयति तद्रूपम्। तस्मात् शब्दः नाम अपि अस्ति, रूपमपि अस्ति। अनन्तरं केवलं श्रवणपुटे यदा आयाति वैखरी, तद् वस्तुतः तस्य छायया सह आगच्छति। कारणं तत्र सः गुणः, अर्थात् शब्दस्य गुणः वैखर्यां भवति, वैखर्यां भवति। यदा वयम् उच्चारणं कुर्मः या वैखरी, तद् वस्तुतः शब्दस्य गुणः तत्र भवति। तर्हि शब्द एव किं नामरूपेण अर्थरूपेण च वर्तते, उपादानकारणरूपेण वर्तते एतस्य संसारस्य। अन्यथा तु शब्दश्रवणेन अर्थप्रतीतिः भवितुं न अर्हति इत्याशयः तस्य। एतावदेव एतस्य विवरणं, किञ्चित् दीर्घं विवरणमस्ति। तस्मात् अस्माभिः किं ज्ञातव्यमस्ति? शब्दस्य परिणामः एव अयं संसारः, न अन्यत् इति अस्माभिः अवगन्तव्यम् इत्यर्थः। तत्र एतस्मिन् विषये किञ्चित् चर्चा अस्ति अत्र, तदहं पूर्वम् उक्तवान्। किञ्चित् इतोपि वयं तत् पश्यामः। यद्यपि पश्यतु, यद्यपि तत्र इतः आरम्भः, यद्यपि उपादान समसत्ताग कार्यापत्तिः परिणामः, यथा दुग्धस्य दधि भवनम् उभयोरपि व्यावहारिक सत्वात् उपादान विषमताक कार्यापत्तिः विवर्तः, यथा शुक्तिकायाः रचद भवनम्। एतद्वयम् अत्र उक्तमस्ति। अर्थात् परिणामः अपि अस्ति, विवर्तः अपि अस्ति। परिणामस्य उदाहरणं दत्तमस्ति दुग्धस्य दधि भवनम्, शुक्तिकायाः रचद भवनम्। यदा शुक्तिका अस्ति, प्रकाशे किञ्चित् शैनिंग भवति, तर्हि रजतमिव भासते। तर्हि तत्तु तस्य वदति, किं वदति? विवर्तः इति उच्यते। तर्हि शब्दस्य परिणामोऽयम् इति उपक्रम्य विश्वं व्यवर्तत इति उपसंहारात् पूर्ववर्तिकाले परिणामविवर्तयोः पर्यायत्वम् आसीत् इति प्रतीयते। तत्र आरम्भः कथमस्ति? श्लोके शब्दस्य परिणामोऽयम् इति अस्ति। श्लोकस्य अन्ते किमस्ति? विश्वं व्यवर्तत इति, अर्थात् विवर्तते इति। तर्हि आरम्भः परिणामः इति उच्यते, अन्ते विवर्तः इति उच्यते। तर्हि वस्तुतः एतस्मात् अस्माभिः किम् अवगन्तव्यम् इति विवरणकारः वदति। पूर्ववर्तिकाले
पूर्ववर्तिकाले पुरातनकाले परिणाम विवर्तयोः पर्यायत्वम् आसीत् इति प्रतीयते। अर्थात् एतद्द्वयमपि समानार्थे एतयोः द्वयोः शब्दयोः प्रयोगः भवति स्म इति अस्माभिः ज्ञातव्यम्। अत एव शान्तरक्षितेन तत्त्वसङ्ग्रहे एकः श्लोकः कृतः अनादिनिधनं ब्रह्म इत्यस्य विवरणे। अनादिनिधनमिति कारिकां नाशोत्पादसमालीढं ब्रह्म शब्दमयं च तत् यत् तस्य परिणामोऽयं भावग्राम प्रतीयते इति अर्थतः अनुवदता विवर्तपदम् अपहाय परिणामपदं प्रयुक्तम्। अर्थात् अनादिनिधनं ब्रह्म इति सूक्त कारिकायाः विवरणं कुर्वन् आसीत्। तस्य किं कृतमासीत्, तत्र तस्य अर्थतः अनुवादः आसीत् संस्कृतेन। तत्र श्लोकरूपेण तस्य परिवर्तनम् अनुवादः आसीत्। नाशोत्पादासमालीढं ब्रह्म शब्दमयं च तत् यत् तस्य परिणामोऽयं भावग्राम प्रतीयते। विवर्तते अर्थभावेन प्रक्रिया जगतो यतः इत्यस्य यत् तस्य परिणामोऽयं भावग्राम प्रतीयते इति आचार्यः। तत्र विवर्तपदं निष्कास्य तत्र परिणामशब्दः प्रयुक्तः तस्यां कारिकायां श्लोके, तस्मिन् श्लोके विवर्तपदं निष्कास्य तत्र कारिकायां परिणामपदस्य प्रयोगं कृतवान्। तर्हि तत्र तस्मादेव तत्र पश्यतु विवर्तपदम् अपहाय परिणामपदं परिमाणपदं प्रयुक्तं परिणामपदं प्रयुक्तम्। अत एव च भवभूतिना पृथक् पृथक् आश्रियते विवर्तान् आवर्तबुद्बुदतरङ्गमयान्विकारान् इति जलविकारे तरङ्गादौ विवर्तपदं प्रयुक्तम्। तत्र जलविकारे तरङ्गादौ विवर्तपदं प्रयुक्तमस्ति। तद् विवर्तमिति जलस्य बुद्बुदरूपेण विवर्तः भवति इति। एवं च शब्दब्रह्मणा जगत् परिणामो वा विवर्तो वा इति वाक्यपदीयकृताम् अभिमतः इति निर्धारयितुं दुश्शकमिति प्रतीयते। एतदेव अहं पूर्वम् उक्तवान्। एतेन किं भवति, वाक्यपदीयकारः किं वक्तुमिच्छति, शब्दस्य परिणामः वा विश्व, शब्दस्य विवर्तः वा विश्व, अथवा विवर्तपरिणामयोः समानार्थः वा इति तत्र कश्चन दुश्शकः विषयः अस्ति। तथापि सूक्ष्मेक्षिकया शब्दब्रह्म विवर्त एव जगदित्यत्र वाक्यपदीयकृताम् अभिमतः इति प्रतीयते। तावद् उक्त्वा तत्र एवं वदति, किञ्चित् सूक्ष्मरूपेण पश्यामः चेत् शब्दब्रह्म विवर्त एव जगत् इत्यत्र अर्थात् शब्दब्रह्मणः विवर्त एव जगत् इत्यत्र वाक्यपदीयकृताम् अभिप्रायः, वाक्यपदीयकारस्य तत्र अभिप्रायः इति तत्र प्रतीयते इति वदति। विवरणं बहु दीर्घमस्ति एतस्य, भवन्तः यथा समयानुसारं पठित्वा पश्यन्तु। अहं तावद् विवरणम् इदानीं कर्तुं न शक्नोमि, महद् विवरणम् अस्ति। तेन कारणेन अहम् अत्र इदानीम् एतं श्लोकम् अत्र समापयामि। अवगतं स्यात् इति मन्ये। वयम् अग्रे गच्छामः। यदि कोऽपि संशयः अस्ति भवन्तः प्रष्टुं शक्नुवन्ति, अन्यथा वयम् अग्रे गच्छामः। पठामि। तत्र अन्वयः तु विशेषतया किमपि कर्तव्यं नास्ति, तद् वयं पूर्वम् उक्तवान्। अयं शब्दस्य परिणामः इति आम्नाय विदः विदुः एतद्विश्वं प्रथमं तन्तोभ्यः व्यवर्तत इति तत्र अन्वयः। अग्रे शब्दस्य परिणामोऽयं इत्याम्नाय विदो विदुः छन्दोभ्य एव प्रथमम् एतद्विश्वं व्यवर्तत। पश्यतु, एतदां पश्यामि अस्मिन् ग्रन्थे अत्यधिकदीर्घं व्याख्यानम् एतस्याः कारिकायाः अस्ति।
भवन्तः पठित्वा पश्यन्तु, अन्यथा कदाचित् एकवारं केवलम् एतस्य विषये वयम् उपविशामः घण्टाद्वयम्। इदानीं न भवति, कारण सामान्यवर्गे एतत् विवरणं कर्तुं न शक्यते। अस्तु, इदानीं प्रश्नः अग्रिमः। घटः, पटः इत्यादयः शब्दस्य परिणामविशेषः इति वयं स्वीकुर्मः। किमिति? घटः, पटः इत्यादयः शब्दस्य परिणामः इति वयं स्वीकुर्मः। तर्हि मृत्परिणामः अस्ति घटः, मृत्परिणामः अस्ति घटः। मृत्परिणामे घटे वयं मृत्स्वरूपं द्रष्टुं शक्नुमः, मृत्तिकां द्रष्टुं शक्नुमः। मृत्स्वरूपे घटे, मृत्परिणामे घटे, मृत्परिणामः अस्ति खलु घटः। घटः नाम किमस्ति? मृतः परिणामः, मृत्तिका अस्ति, तस्याः परिणामः। तर्हि तत्र मृत्स्वरूपं वयं द्रष्टुं शक्नुमः। तर्हि घटस्वरूपे शब्दस्वरूपस्य अवबोधं कुत्र भवति इति प्रश्नः। यदा वयं मृत्परिणामे घटे मृत्स्वरूपं पश्यामः, तर्हि घटस्वरूपे शब्दस्वरूपं किमस्ति? घटमित्यत्र स्वरूपे तस्य शब्दस्वरूपं यदा मृत्स्वरूपं दृश्यते इव घटस्वरूपे शब्दस्वरूपं च अवबोधः भवेत् खलु, भवितुमर्हति खलु इति प्रश्नः। तदा अस्ति चेत् कुत्र अस्ति, कथमस्ति इति विषये अग्रिमा कारिका। तत्र कारिकां पठ। इति कर्तव्यता लोके सर्वा शब्दव्यपाश्रयाः यां पूर्वाहितसंस्कारो बालोऽपि प्रतिपद्यते। पुनरेकवारम्। इति कर्तव्यता लोके सर्वा शब्दव्यपाश्रया यां पूर्वाहितसंस्कारो बालोऽपि प्रतिपद्यते। लोके इति कर्तव्यता लोके सर्वाः शब्दव्यपाश्रयाः यां पूर्वाहितसंस्कारः बालोऽपि प्रतिपद्यते इति तत्र पदच्छेदः। लोके, लोके इत्युक्ते कुत्र? लोकव्यवहारे इत्यर्थः। लोके इत्युक्ते सर्वाः प्रकाराः लौकिकव्यवहारः। लोके सर्वाः, लोकव्यवहारे सर्वाः इत्युक्ते सर्वप्रकारस्य लोकव्यवहारेषु अपि सर्वे प्रकाराः। इति कर्तव्यता लोके सर्वाः इति कर्तव्यताः। लोकव्यवहारे एवं एतत् करणीयम्, एवं एतत् करणीयम्, एतत् कार्यम् एवं निर्वहणीयम्, एतत् प्रकारेण एकवाक्यं वक्तव्यम् इत्यादि सर्वप्रकारस्य लोकव्यवहारः इति तत्र सर्वम् अन्तर्भवति। सर्वम् अन्तर्भवति। एकं कार्यं कथं करणीयम्, एकं कार्यं कथं वक्तव्यम् इत्यादि सर्वकार्याणि अपि लोके सर्वाः अपि इति कर्तव्यताः शब्दव्यपाश्रयाः भवन्ति। कर्तव्यमिति सर्वव्यवहारः इति शब्दः प्रकारवचनः। यदा तत्र इति कर्तव्यता इति स्वार्थे तल् प्रत्ययान्तः शब्दः सः। व्यपाश्रयः मूलम् अस्य इति
शब्दः व्यपाश्रयः मूलम् अस्य इति शब्दव्यपाश्रयः। इत्युक्ते शब्दम् अनुपन्यस्य कोऽपि कमपि कस्मिंश्चिदपि व्यवहारे प्रवर्तितुं न शक्नोति इत्यर्थः। पश्यतु, शब्दः व्यपाश्रयः मूलम्। शब्दम् अनुपन्यस्य कोऽपि कमपि कस्मिंश्चिदपि व्यवहारे प्रवर्तयितुं शक्नोति। सर्वो व्यवहारः शब्दमूल एवेति भावः। इत्युक्ते शब्दव्यपाश्रयः इत्युक्ते शब्दाधारिताः इत्यर्थः, शब्दमूलाः इत्यर्थः। विश्वे अस्मिन् संसारे सर्वाः अपि इति कर्तव्यताः, सर्वाः अपि एवमेवं करणीयमिति इति कर्तव्यता इति वदति। कस्मिंश्चित् विषये एतदेवं करणीयम्, एतदेवं करणीयम्, एतदेवं करणीयम् इति कर्तव्यता भवति। यदा वयं वदामः इति कर्तव्यता मूढः जातः, कदाचित् यदा महत्याः समस्याः भवन्ति तर्हि कश्चन इति कर्तव्यता मूढः अभवत् इति उच्यते। इति कर्तव्यता माने अस्मिन् समये किं प्रवर्तितव्यं, किं करणीयम् इति सः कर्तुं निर्णयं कर्तुं न शक्नोति, तस्य नाम इति कर्तव्यता मूढः। तर्हि विश्वे इति कर्तव्यताः, एतदेवं करणीयम्, एतदेवं करणीयम् इति ये व्यवहाराः भवन्ति ते सर्वे व्यवहाराः शब्दव्यपाश्रयाः भवन्ति। शब्दव्यपाश्रयाः इत्युक्ते शब्दाधारिताः इत्यर्थः। शब्दाधारिताः अथवा शब्दमूलाः इत्यर्थः। शब्दव्यपाश्रयाः इत्यस्य शब्दमूलाः इत्यर्थः। याम् इति पुनः याम् इति कर्तव्यतां कथम् अवगन्तुं शक्नोति? तत्र बालकाः भवन्ति, शिशवः भवन्ति। शिशवः नैसर्गिकरूपेण कानिचन कार्याणि कुर्वन्ति, ते भाषां न जानन्ति। तर्हि तेषां व्यवहाराः शब्दाश्रिताः इति कथं वक्तुं शक्नुवन्ति? लघुशिशवः ते भाषां न जानन्ति, ते शब्दानपि न जानन्ति, परन्तु ते कानिचन कार्याणि कुर्वन्ति। तर्हि कथं वक्तुं शक्यते सर्वाणि कार्याणि, सर्वे व्यवहाराः अपि शब्दमूलाः इति? तेषाम् इति कर्तव्यता कथं शब्दाश्रितम् इति वक्तुं शक्यते इति संशयः। तर्हि तस्य विवरणमस्ति कारिकायाः उत्तरभागे। अर्थात् उत्तरभागस्य विषयः अस्ति भिन्नम्, एतस्य अनुबन्धविषयः। बालकाः, शिशवः नैसर्गिकरूपेण कानिचन कार्याणि कुर्वन्ति। शिशु रोदनं करोति, किमपि करोति, किमपि करोति। तत्र तस्य किमपि आवश्यकमस्ति चेत् सः किमपि करोति शिशुः। तर्हि सः भाषां न जानाति, परन्तु तस्य व्यवहारः चलति। तर्हि कथं वयं वक्तुं शक्नुमः भाषां शब्दमूलाः सर्वे व्यवहाराः इति? शिशूनां तत्र का भाषा इति प्रश्नः। तस्य उत्तरमस्ति कारिकायाः उत्तरार्धः। कारिकायाः उत्तरार्धः सः। कथम् इति वदामि। याम् इति कर्तव्यतां किं भवति? बालकानां, शिशूनां जन्मान्तरसंस्कारः भवति इति विषयः। जन्मान्तरसंस्कारेण शिशूनां जन्मान्तरस्य शब्दव्यवहारस्य संस्कारेण ते आद्यदिनेषु कार्याणां निर्वहणं कुर्वन्ति इति आशयः। तद् वस्तुतः पूर्वान्तर जन्मान्तर शब्दव्यवहार ज्ञानम् इति तस्य उत्तरम्। याम् इति कर्तव्यतां प्रतिपद्यते पूर्वम् आहितः संस्कारः
शब्दभावनाख्यः संस्कारः पूर्वाहितसंस्कारः। पूर्वम् आहितः संस्कारः पूर्वाहितसंस्कारः। पूर्वाहितसंस्कारः इत्युक्ते पूर्वजन्मनात् जन्मान्तरात् प्राप्तः शब्दव्यवहारस्य संस्कारः। पूर्वजन्मात् प्राप्तः तत्र संस्कारः, तस्मात् ते कार्याणां व्यवहारं कुर्वन्ति। तस्मात् किं वक्तुं शक्यते? आबालवृद्धं जनानामपि इति कर्तव्यता, अर्थात् व्यवहारकौशलम् इति कर्तव्यता नाम व्यवहारकौशलं शब्दाश्रितम् अस्ति, शब्दमूलः अस्ति इति कारिकायाः आशयः। कारिकायाः एवम् आशयः भवति। तत्र कथं पुनरेकवारम् अर्थात् जन्मान्तरसंस्कारः, जन्मान्तरसंस्कारेण एवं शिशूनां तत्र कर्तव्यनिर्वहणं भवति, व्यावहारिकं निर्वहणं भवति। कारणं भवन्तः जानन्ति, तद् अग्रिमकारिकायाम् इतोपि स्पष्टीकरोति। एकः शिशुः यदा जातः भवति, सः कथं जानाति तदा वायुः उपरि करोति चेत् रोदनं भवति इति? अनन्तरं सः कथं मन्दं मन्दं वाक्याभ्यासं कुर्वन्ति, कथं तस्य अन्तः इन्द्रियाणां प्रवृत्तिः भवति, रोदनं करोति इति कः कथं ज्ञातवान् सः रोदनं करणीयमिति? तत्र रोदनस्य सम्प्रदायं कः कथं जानाति, तस्य प्रोसेस्? तर्हि जन्मान्तरसंस्कारः, जन्मान्तरसंस्कारः इति उच्यते अस्माभिः। तद् जन्मान्तरेण प्राप्नोति, शब्दसंस्कारः भवति, पूर्वजन्मनः संस्कारः, पूर्वम् आहितः संस्कारः। अन्यथा शिशुः कथं यदा उत्पत्त्यनन्तरं सः रोदनं करोति, अनन्तरं सः दुग्धं पिबति मातुः, तर्हि कथं जानाति सः एतत् कथं करणीयमिति? तस्य अभ्यासः कुतः? तद् कथं प्राप्नोति सः? तत्सर्वं पूर्व अस्माकं दृष्ट्या पूर्वाहितसंस्कारः एव। तेन कारणेन अन्यथा सः कथं एतत् किमपि सः अवगन्तुमेव न शक्नोति लोकव्यवहारं। सः पूर्वं तु नासीत्। एवमस्ति। तर्हि लोके सर्वापि व्यवहाराः, सर्वापि इति कर्तव्यताः शब्दव्यपाश्रयाः भवति। याम् इति कर्तव्यतां, याम् इत्युक्ते याम् इति कर्तव्यतां पूर्वाहितसंस्कारः बालः अपि प्रतिपद्यते, जानाति इत्यर्थः। प्रतिपद्यते, प्रतिपद्यते, सोऽपि प्रतिपद्यते, सोऽपि अवगन्तुं स्पष्टम् अवगन्तुं यदा स्पष्टवचसाम् अस्मदादीनां व्यवहारः शब्दपूर्वकः दृष्टः इति तत्साम्येन अस्पष्टवचसां बालानामपि व्यवहारः शब्दपूर्वक एव मन्तव्यः तत्र इति। तत्र कारिकायां पश्यतु, तत्र एवमस्ति। तत्र एतदपि एकवारं द्रष्टव्यं। पश्यतु, स्पष्टवचसाम् अस्मदादीनां व्यवहारः शब्दपूर्वकः दृष्टः। वयं तु स्पष्टवाक्, तर्हि अस्माकं व्यवहारः शब्दपूर्वकः। तत्साम्येन अस्पष्टवचसां बालानामपि व्यवहारः शब्दपूर्वक एव इति मन्तव्यः। तर्हि तत्र एतज्जन्मीय शब्दपूर्वत्वस्य प्रत्यक्षतः बाधेन, अर्थात् तत्र येषाम् एतस्मिन् जन्मनि शिशूनाम् इदानीं तत्र शब्दज्ञानं तु नास्ति, तस्मात् कथं भवति? जन्मान्तरशब्दपूर्वकत्वा आस्तेयम् इति भावः। तस्मात् किं करणीयं भवति? जन्मान्तर पूर्वजन्मनः तत् स्वीकरणीयं भवति इति तत्र एवमेव अस्ति वाक्यपदीय। तत्र वाक्यकाण्डेपि अस्ति एतस्मिन् विषये। वाक्यपदीये वाक्यकाण्डे साक्षात् शब्देन जनितां भावनानुगमेन वा इति कर्तव्यतायां तां न कश्चित् अतिवर्तते इति। तत्र इतोपि एतादृश एक आशयस्य कारिका कुत्रापि अस्ति। तत्र कस्मिन् वाक्यकाण्डे तत्र एका कारिका दृश्यते द्वितीयाध्याये इति। तावत्पर्यन्तम् एतस्य विवरणमस्ति। योगे सर्वाः इति कर्तव्यताः शब्दव्यपाश्रयाः भवति। याम् इति कर्तव्यतां पूर्वाहितसंस्कारः बालः अपि प्रतिपद्यते
इति कारिकायाः अन्वयः। एतावत् तस्य विवरणम्। कारिकां पठामः। इति कर्तव्यता लोके इति कर्तव्यता लोके कर्तव्यता लोके सर्वा शब्दव्यपाश्रया सर्वा शब्दव्यपाश्रया यां पूर्वाहितसंस्कारः यां पूर्वाहितसंस्कारः संस्कारः बालोऽपि प्रतिपद्यते। बालोऽपि बालोऽपि प्रतिपद्यते। इदानीं